ॐ दुर्भिक्षं देवलोकेषु मनूनामुदकं गृहे एतावाचः प्रवदन्तीः वैद्युतो यान्ति सैशिरीः ता अग्निःपवमाना अन्वैक्षत इह जीविकामपरिपश्यन् तस्यैषा भवति इहेहवस्व तपसः मरुतः सूर्यत्वचः शर्म सप्रथा आवृणे अतिताम्राणि वासा पुंसि अष्टिवज्रिशतघ्नि च विश्वे देवा विप्रहरन्ति अग्निजिह्वा असश्चत नैव देवो न मर्त्यः न राजा वरुणो विभुः नाग्निर्नेन्द्रो न पवमानः मातृकच्च न विद्यते दिव्यस्यैका धनुरार्त्निः पृथिव्यामपराश्रिता तस्येन्द्रो वम्रिरूपेण धनुर्ज्यामछिनत् स्वयं तदिन्द्रधनुरित्यज्यम् अभ्रवर्णेषु चक्षते एतदेव संयोर्बार्हस्पत्यस्य एतद्रुद्रस्य धनुः रुद्रस्य त्वेव धनुरार्त्निः शिर उत्पिपेश सप्रवर्ग्योऽभवत् तस्माद्यः सप्रवर्ग्येण यज्ञेन यजते रुद्रस्य शशिरः प्रतिदधाति नैनगुं रुद्र आरुपो भवति य एवं वेद ॐ।